वन्दे तमच्युताम् ॐ अच्युताय ओम अच्युताय। ભગવાન રાખો. હોતી ભગવાન રાખો. ઓ, જોઈ યાર, પછી અભિષેક આવે. આ બધી કામ. नानीहरू आए सबै कहिले काम म सबको भिजाइदिउँ त एकदम। आउँछ नि गर्छ त। तरोजन्तु विश्वातो दग्धासो अपरीतास उर्विरा देवायो यथा सदमिर्विरे आसन्न प्रायुवो रक्षितारो दिवे दिवे देवानां भद्रासु मतिरेजूयतां देवानां रातिरविनो निवर्तताम। देवानां सख्यमुपसेदिना वयं देवान आयुः प्रतिरन्तु जीवसे ताम्बूर्वया निविदाहु महे वयं भगं मित्रमदिति दक्ष्यमस्तिदम् अजमणं वरुणगुं सोममश्विना सरस्वतीनः सुभगामयस्करत्र तन्नो वातो मयो भुवातु वेगजं तन्माता पृथिवीर्पितायौ मयो भुवस्तदश्विन शृणुतं विष्ण्यायुवं तमीशानन्दगतस्थस्तुतस्रतिन्द्रियं धिन्वमसेहुमहे वयम् यथा वेदसा मसुकिने रक्षिता वायुरतः स्वस्ताये स्वस्ति न इन्द्रो वृधसवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु बृहस्पतिर्मरुतः वृष्णिमातरः शुभं यावानो विदधे भुजग्मयः अग्निर्युवामनवः सूर्यचक्षसो अवसागमन्यः भद्रं कणेभिः शृणुयामदेव भद्रं पश्येम सविदत्ताः स्थिरैरङ्गे तुष्टुवागुंसस्तनु विव्यसेमहि देवहितं जलायुः शतमिन्द्रशरदो अन्तिदेव जता सम्झिने आमैलाई भन्नु। अरे पुत्रासो यत्र पितरो भवन्ति। अनि धन्न सोध्ने आयो क्या भाइ चाहिँ यहाँको नाति के को यौः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिः शान्तिः सर्वगो शान्तिः शान्तिरेव शान्तिः सदा शान्तिरेधि विश्वानि देव सवितर्दुरितानि सबै कान्छोलाई बिर्सेछ नि हौ। आसुः सहना भवतु तेजस्विनावधीतमस्तु ॐ शान्तिः शान्तिः शान्तिः। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु। भगवते भवेत्। उठेर श्रीशैले सदया।